ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तनपुंसकलिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 11 पाठः गतपाठः प्रवृत्तः। अस्मिन् 11 पाठे तत्र वयं सर्वादौ उदन्तान् शब्दान् पठितवन्तः, नाम ह्रस्वोकारान्तान् शब्दान् पठितवन्तः। तत्र मधुमधुनि मधूनि, हे मधो हे मधु इत्यादीनि रूपाणि दृष्टानि। अम्बादीनां शब्दानामपि रूपाणि इत्थमेव भवन्ति इत्येतस्मिन् विषये तत्र अस्माभिः दृष्टम्। ततश्च सानुशब्दस्य स्नुरादेशः भवति, स्नुः इति आदेशः भवति। मांसप्रतना मांसप्रत्सनोवाच्याः इत्यनेन वार्तिकेन। अतः स्नुनि सानूनि इत्यादीनि रूपाणि तत्र सविकल्पम् अस्माभिः साधितानि। ततः तत्र प्रियक्रोष्ठशब्दः दृष्टः, तस्य प्रियक्रोष्ठूनि इत्यादीनि रूपाणि साधितानि। प्रियक्रोष्ठूनि प्रियक्रोष्ठूनि तत्र उक्तं त्रिज्वद्भावात् पूर्वविप्रतिषेधेन नुम् भवत्येव इति। अर्थात् तत्र वृद्ध्यौत्त्वत्त्रिज्वद्भावगुणेभ्यः नुम् पूर्वविप्रतिषेधेन इत्यस्य वार्तिकस्य प्रवृत्तिः भवति। तादौ पुंवत्वपक्षे प्रियक्रोष्ट्रा प्रियक्रोष्ठुना प्रियक्रोष्ट्रे प्रियक्रोष्टवे इत्यादीनि रूपाणि भवन्ति। अन्यत्र तु नाम पुंवत्वाभावपक्षे तु त्रिज्वद्भावात् पूर्वविप्रतिषेधेन नुम् एव प्रवर्तते। अतः प्रियक्रोष्ठुना प्रियक्रोष्ठुने इत्यादीनि च रूपाणि तत्र सम्भवन्ति। षष्ठ्यां तु प्रियक्रोष्ठूनाम् इति एकमेव रूपं, कुतः नुमचिरत्रिज्वद्भावेभ्यः नुट्पूर्वविप्रतिषेधेन इति तत्र उक्तत्वात्। एवञ्च उकारान्ताः शब्दाः पठिताः। ऊकारान्तेषु शब्देषु सुष्ठु लुनाति इति सुलूः इति एकः शब्दः अस्माभिः विशिष्टः तत्र पठितः। ततश्च तत्र इति ऊकारान्तः शब्दाः अस्माभिः व्याख्यायां ये विचाराः उपस्थापिताः तान् विचारान् पुरस्कृत्य पठिताः। ततः तत्र एतावानेव विषयः अस्माभिः गतपाठे पठितः। गतपाठे व्याख्यायाः नाम गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। पुंवत्वाभावपक्षे तु यणं बाधित्वा नुम् ङे प्रभृतिषु पुंवत्वाभावे वृद्ध्यौत्व इति पूर्वविप्रतिषेधेन नुमि सुलुने पुंवत्वे तु सुल्वे इत्यादिरूपद्वयम् इत्युदन्ताः। एवं रीत्या एतावान् भागः तत्र अस्माभिः स्पृष्टः। ततः अनन्तरम् अधुना तावत् अग्रिमस्य पाठस्य आरम्भः क्रियते। अग्रिमश्च पाठः अयं तत्र 18 पाठः, क्षन्तव्यः 12 पाठः अजन्तनपुंसकलिङ्गप्रकरणस्यास्य अस्माकं क्रमे भवति। समीचीनम्। अतः तत्र द्वादशस्य अस्य पाठस्य आरम्भे वयं पश्यामः व्याख्याता किं कथयति। अथ ऋदन्ताः निरूप्यन्ते इति। नाम ऋकारान्ताः ये शब्दाः वर्तन्ते तेषां निरूपणं क्रियते इति भावः। नपुंसकलिङ्गे धातृ इति मूले पश्यामः यदि धातृ इति दत्तं वर्तते।
कथयति ददहाति इति धातृ नाम दुधाय धारणपोषणयोः इति यः धातुः वर्तते, अर्थात् धा इति यः धातुः वर्तते, तस्मात् धातोः तत्र क्विब् वा विच् वा प्रत्ययं कृतप्रत्ययं विधाय अयं धातृशब्दः सिद्धः भवति। समीचीनं। तत्र प्रथमाविभक्तेः एकवचने धातृ इत्येव रूपं भवति। तत्र कथयति व्याख्याता नलुमता इति निषेधादनं न लुमताङ्गस्य, यतोहि इङन्तमेव इदमपि वर्तते। यथा वारि इत्यत्र न लुमताङ्गस्य इति निषेधवशात् अनं न भवति इति अस्माभिः पठितं, तद्वद् अत्रापि प्रकृते अपि तत्र अनं न भवति इति। एवं खलु। अतः तत्र धातृ एतावदेव नाम सुप्रत्ययः यः वर्तते तस्य लोपः खलु क्रियते स्वमोर्नपुंसकात् इत्यनेन। अतोम् इत्यस्य तु प्रवृत्तिः न भवति अदन्ताङ्गाभावात्, नाम अदन्तः शब्दः नास्ति एषः तु ऋदन्तः शब्दः वर्तते। अतः समीचीनं। ततः तत्र उच्यते अग्रे धातृणी इति, नाम द्विवचने। यथा वारिणी इति साधितं तद्वदेव नुमि सति अन्यः विशेषः केवलः णत्वमेव। कथयति इकोच् इति नुमि, इकोच् विभक्तौ इत्यनेन नुं भवति। ऋवर्णान्नस्येति णत्वं, ऋवर्णान्नस्य णत्वं वाच्यम् इति वार्तिकेन ऋवर्णात् परतः तत्र नकारः यः वर्तते तस्य नकारस्य णत्वं भवति। एवं खलु। परन्तु अस्य वार्तिकस्य अपेक्षा का इति अवगन्तव्यं, मया तु अवगन्तव्यं। सन्देहः कः जातः इति चेत् अट्कुपाङ्नं व्यवायेपि इत्यनेन एव णत्वं भवितुमर्हति खलु। यतोहि नुं यः वर्तते सः विहितः वर्तते। सत्यं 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 सत्यम्। अटुकुवाङ्नुम् इत्यनेन न सम्भवति सूत्रं। सत्यं। यतोहि तत्र तु रसाभ्याम् इत्यस्य एव अनुवर्तनं भवति खलु। रसाभ्यां नूनस्समानपदे इत्यस्य एव अनुवर्तनं तत्र भवति। रेफः षकारश्च एतद् निमित्तद्वयमेव तत्र परिगण्यते। ऋवर्णस्तु निमित्तत्वेन तत्र नैव खलु परिगण्यते। नुं तत्र ऋवर्णत्वेन न परिगण्यते इति कृत्वैव तत्र अस्य वार्तिकस्य अपेक्षा वर्तते ऋवर्णान्नस्य णत्वं वाच्यम् इति। अतः धातृणी इति रूपं तत्र भवति। औ स्थाने शी इति आदेशः भवति नपुंसकाच्च इति तु वयं जानीमः एव। बहुवचने धातॄणि इति च रूपं तत्र भवति। नाम तदेव व्याख्याता कथयति जश्शसोः शिभावे नुमि इकोचि विभक्तौ इत्यनेन नुमि सति सर्वनामस्थाने च, नाम सर्वनामस्थाने च सम्बुद्धौ इति दीर्घेणत्वम् एतेन सूत्रेण दीर्घः विधीयते, णत्वं च तत्र लब्धं भवति। अतः बहुवचने अपि धातॄणि इति णत्वयुक्तं रूपं भवति। कथयति नलुमता इति निषेधस्य अनित्यत्वात् सम्बुद्धिनिमित्तको ह्रस्वस्य पक्षे गुणः। एवं खलु। अतः यथा हेवारे हेवारि इति रूपद्वयं गुणविकल्पेन न लुमताङ्गस्य इत्यस्य निषेधविकल्पेन रूपद्वयं यथा साधितम् अस्माभिः तद्वद् अत्रापि
हे धातः हे धातृ इति गुणः पक्षे नाम तत्र ऋतोङि सर्वनामस्थानयोः एतेन तु गुणः न स्यात् खलु ह्रस्वस्य गुणः इत्यनेन यतोहि ऋतोङि सर्वनामस्थानयोः इत्येतत् सर्वनामस्थानकत्वं परतः सर्वनामस्थानं परतः नास्ति खलु कुतः सुडनपुंसकस्य अनपुंसकस्य एव सुट् सर्वनामस्थानसंज्ञकः भवति बहुवचने तु आदेशभूतः यः शी वर्तते तस्य सर्वनामस्थानसंज्ञा भवति तत्तु अङ्गीकुर्मः परन्तु अत्र तादृशी स्थितिरेव खलु नास्ति अतः समीचीनं ततः आं तर्हि हे धातः हे धातृ इति रूपद्वयं नपुंसकलिङ्गे अस्य भवति इति भावः सम्यक् अग्रे व्याख्याता कथयति धारणकर्तृत्वरूपप्रवृत्तिनिमित्तैक्यात् तादावचि नाम धारणकर्तृत्वरूपं यत् प्रवृत्तिनिमित्तं वर्तते तत्तु एकमेव नाम तत् पुल्लिङ्गे अपि भवितुमर्हति स्त्रियामपि भवितुमर्हति नपुंसकलिङ्गे अपि भवत्येव तत्र तुल्यत्वं वर्तते तुल्यैकनिमित्तत्वं वर्तते कथयति तादावचि पुंवत्वविकल्प इत्यत आह नाम तादावचि परतः पुंवत्वस्य विकल्पः भवत्येव एवं खलु तर्हि पुंवत्वपक्षे पुंवद्रूपाणि भविष्यन्ति तदभावपक्षे यथा यथं नुमः प्राप्तिः भविष्यत्येव इत्यत आह किमाह धात्रा धातृणा इति रूपद्वयं प्रदत्तं वर्तते मूले पुंवद्भावपक्षे तत्र नुं न भवति इति कृत्वा यण् भवति तावदेव धातृ आ इको यणचित्तनेन यणि सति धात्रा इति रूपं तत्र सिद्धं भवति पक्षे तु इकोचि विभक्तौ इत्यनेन नुं भवति अतः धातृ न आ तत्र धातृणा इति रूपं पक्षे भवति समीचीनं ततः अग्रे कथयति नाम द्विवचने अत्र धातृभ्याम् इति रूपं बहुवचने धातृभिः व्याख्याता तत्र कथयन्नस्ति चतुर्थीविभक्तेः एकवचनस्य रूपद्वयं धात्रे धातृणे अर्थात् पुंवद्भावपक्षे यणि सति धात्रे इति रूपं भवति तदभावपक्षे धातृणे इति च रूपं भवति षष्ठीविभक्तेः नैव चतुर्थी द्विवचने धातृभ्यां बहुवचने धातृभ्यः इति च रूपं भवति तत्र पञ्चमीविभक्तेः एकवचने विकल्पेन रूपद्वयं व्याख्यात्रा उच्यमानं वर्तते धातुः धातृणः अर्थात् पुंवत्वपक्षे धातुः इति रूपं भवति तदभावपक्षे धातृणः नाम नुमि सति धातृणः इति रूपं भवति पञ्चमी द्विवचने धातृभ्यां बहुवचने धातृभ्यः ततः तत्र षष्ठीविभक्तिः या वर्तते तत्र च एकवचनं यद् वर्तते तत्र धात्रोः धातृणोः इति रूपद्वयं भवति परन्तु आम् षष्ठीविभक्तेः एकवचने पञ्चमी वदेव रूपं धातुः धातृणः द्विवचनस्य रूपं व्याख्यात्रा प्रदत्तं वर्तते किं धात्रोः धातृणोः इति ओसि परतः पुंवत्वपक्षे यणि सति धात्रोः इति रूपं भवति तदभावपक्षे नुमि सति धातृणोः नुमि णत्वे च सति धातृणोः इति च रूपं तत्र भवति बहुवचने तु नुं न भवति नुमचिरतृज्वद्भावेभ्यः नुट्पूर्वविप्रतिषेधेन इत्यनेन नुटः एव तत्र प्रवृत्तिः भवति अतः तत्र धातॄणां
नुट् भवति चेत् नामि इत्यनेन दीर्घः भवति। धातॄणाम् इति एकमेव रूपं तत्र भवति। बहुवचने आम् बहुवचनस्य रूपं सिद्धं। सप्तमी एकवचने अधुना तत्र रूपद्वयं यद्वर्तते तद् अस्माभिः द्रष्टव्यं। धातरि धातृणि इति। तद् धातरि इति ङि प्रत्यये परतः ऋतोङि सर्वनामस्थानयोः इत्यनेन तत्र गुणः भवति। ऋवर्णस्य स्थाने अर् इति गुणः भवति। धातर् इ धातरि इति सिद्ध्यति। ततश्च पक्षे तत्र नाम पुंवत्वाभावपक्षे नुमागमः भवति। धातृ न इ धातृ णत्वे च सति धातृणि इति रूपं सिद्धं भवति। मूले कथयति एवं ज्ञातृकर्त्रादयः नाम ज्ञातृकर्तृ इत्यादयः अन्येऽपि शब्दाः येषां भाषितपुंस्कत्वं वर्तते तेषां सर्वेषामपि रूपाणि धातृशब्दवत् वर्तते। आम्, भाषितपुंस्कत्वं यदि नास्ति अपि कस्यचित् ऋकारान्तस्य शब्दस्य नपुंसकलिङ्गे विद्यमानस्य तर्हि तत्र पुंवद्भावाश्रितानि कार्याणि न भविष्यन्ति। नाम विकल्पत्वेन रूपाणि तत्र न भविष्यन्ति। एकविधमेव रूपं तत्र सर्वत्रापि भविष्यति इत्येव विशेषः। सम्यक्। इत्युरदन्ताः नाम इत्येवं रीत्या ऋकारान्ताः शब्दाः अत्र सिद्धाः भवन्ति इति भावः। समीचीनं। ततः अग्रे व्याख्याता कथयति अथ ओदन्ता निरूप्यन्ते। सर्वविधशब्देषु अधुना ओकारान्ताः ये शब्दाः वर्तन्ते तेषां निरूपणम् अधुना करिष्यामः। सम्यक्। अतः कथयति नाम यः शब्दः स्वीकर्तव्यः वर्तते तं शब्दम् उपस्थापयति। यद्यपि अत्र एकं सूत्रम् अपि अग्रे आगमिष्यति। तत्सूत्रं पश्चात् पठिष्यते, परन्तु अत्र ओकारान्तत्वेन यः शब्दः स्वीकर्तव्यः वर्तते तद्विषये आदौ अत्र उच्यमानं वर्तते। कथयति प्रकृष्टाद्यौः यस्य इति बहुव्रीहौ प्रद्योशब्दस्य नाम प्रद्योशब्दः तत्र भवति। ह्रस्वो नपुंसके इति ह्रस्वः नाम ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः भवति। कथयति नाम ह्रस्वः एतावता न जातः वर्तते, परन्तु तत्र कथयति इति ह्रस्वः प्राप्नुवन् येषां ह्रस्वाभावात् तेषां द्विस्थानत्वेन अ इ उ ऋ लृ इत्येतेषां ह्रस्वानाम् अन्तरतमत्वाभावात् अन्यतरस्थानसाम्याश्रयणे अवर्णादिषु यस्य कस्यचित् अनियमेन पर्यायेण वा प्राप्तौ इदम् आरभ्यते। अत्र अहम् आदौ सरलतया बोधयामि, तत्पश्चात् प्रतिपङ्क्तिप्रतिपदमादाय व्याख्यातारमपि द्रक्ष्यामः। प्रकृष्टाद्यौः यस्य बहुव्रीहौ इति बहुव्रीहिं प्रकृष्टाद्यौः यस्य इति बहुव्रीहिं कृत्वा प्रद्यो इति शब्दः लब्धः खलु ओकारान्तः। अस्य ह्रस्वः करिष्यते। ह्रस्वत्वेन अत्र उकारः एव आगमिष्यति। प्रद्यु इति शब्दः उकारान्तत्वेन एव अत्र श्रोष्यते। तत्सर्वम् अस्ति, तत् सत्यम् अस्ति, परन्तु समस्या एषा उकारः कथं वा अस्य ओकारस्य स्थाने आगच्छेत् वा न वा। यतोहि एचां 12 तेषां ह्रस्वाभावात् एचां तु 12 एव भेदाः भवन्ति, तेषां ह्रस्वभेदः एव कोऽपि नास्ति।
ह्रस्वः न भवत्येव इति अस्माभिः पूर्वं पठितं विस्तरेण। तर्हि तेषां ह्रस्वः एव यदि नास्ति तर्हि अस्य ओकारस्य स्थाने उकारः अपि कथम् आगच्छेत् इत्यस्ति विषयः। अतः अपि च समस्या ओकारः यः वर्तते अथवा ये च वर्णाः ये वर्तन्ते, एकारः वा ओकारः वा, सः द्वयोः वर्णयोः मेलनेन भवति। सन्ध्यक्षरत्वं तस्य वर्तते। अ उ अनयोः मेलनेन ओ इति सिद्ध्यति। अ इ अनयोः मेलनेन ए इति सिद्ध्यति। सम्यक्। किञ्च प्रकृते ओकारस्य उच्चारणस्थानं यदि पश्यामः तर्हि ओदोतौः एदैतोः कण्ठतालु ओदोतोः कण्ठोष्ठम् इति खलु उच्यते। नाम ययोः वर्णयोः मेलनेन एकारस्य ओकारस्य ऐकारस्य औकारस्य वा निर्माणं जातं वर्तते, तयोः कश्चन एकः ह्रस्वः भवितुम् अर्हति, अङ्गीकुर्मः। यथा ओकारः, अस्य निर्माणम् अकारस्य उकारस्य च सन्धिकार्यद्वारा जातं भवति। एकारः अकारस्य इकारस्य च द्वारा जातं भवति। समीचीनं। तर्हि याभ्याम् अस्य ओकारस्य निर्माणं जातम् अस्ति तौ तु ह्रस्वौ स्तः स्वस्वस्थाने, एवं खलु। परन्तु ह्रस्वौ स्तः चेदपि तत्र सः एव आगन्तुं शक्नोति यः स्थानसाम्यम् एतेन ओकारेण सह भजेत ह्रस्वत्वेन। इति चेत् कस्यचित् एकस्य स्थानसाम्यम् ओकारेण सह नास्ति, अपरस्यापि नास्ति, अकारस्यापि नास्ति, केवलस्य इकारस्यापि नास्ति। यतोहि ओकारः केवलः अकारस्थानवान् नास्ति, न च केवलः नाम अकारस्य यदुच्चारणस्थानं तदेव उच्चारणस्थानम् अस्य ओकारस्य स्यात् इति नास्ति। अथवा उकारः नाम अकारम् उकारं मेलयित्वा खलु ओ इति वयं कुर्मः। उकारः यः अस्ति तस्य यद् उच्चारणस्थानं वर्तते तदेव ओकारस्य इति नास्ति इत्यपि नास्ति। अतः कः स्यात् अनयोः केवलं ह्रस्वधर्मं पुरस्कृत्य अकारो वा इकारो वा अस्य अकारस्य ओकारस्य क्षन्तव्यः अकारो वा उकारो वा अस्य ओकारस्य स्थाने स्यात्, उभयोः कश्चन अपि स्यात् इति तत्र जिज्ञासा जायते। नाम अनियमः जायते, को वा अस्य स्थाने भवतु इति। तदेव व्याख्याता कथयन्नस्ति। अतः अधुना व्याख्यातारम् अत्र शृणुमः यदि, तर्हि काचित् स्पष्टता स्यात्। कथयति, ह्रस्वोनपुंसकेति ह्रस्वः प्राप्नुवन् एचां ह्रस्वाभावात् तेषां द्विस्थानत्वेन, नाम अ इ उ ऋ लु, अस्माकं तु प्रयोजनमत्र अ उ इत्यस्य एव वर्तते। अ इ इति चिन्तनीयं, क्व ए इत्यत्र। समीचीनं। ऋ लु इत्यनयोः वर्णयोः सद्यः प्रसङ्गः नास्ति। अस्तु, अग्रे पश्यामः। इत्येतेषां ह्रस्वानाम् अन्तरतमत्वाभावात्, नाम एते ये ह्रस्वाः वर्णाः वर्तन्ते, यतः प्रसङ्गे सति सदृशतमः एव खलु आदेशः भवति, ओ इत्यस्य स्थाने सः एव आगन्तुं शक्नोति यः तत्र स्थानसाम्यं भजते। वा न वा? परन्तु अन्तरतमत्वमपि नास्ति, आन्तर्यं नाम सादृश्यमपि नास्ति येन केनापि। ओ इति अस्ति, सः अकारेण उकारेण च, नाम अकार उकारयोः मेलनेन जातः चेत् कश्चन एकः तस्य स्थाने आगन्तुं न शक्नोति। कुतः?
ह्रस्वः अस्ति चेत् अङ्गीकुर्मः, परन्तु अन्तरतमत्वं नास्ति, नाम सादृश्यं नास्ति, स्थानसाम्यत्वं नास्ति इति भावः। कथयति तदेव कथयति ह्रस्वानाम् अन्तरतमत्वाभावात् अन्यतरस्थानसाम्याश्रयणे, नाम कस्यचित् एकस्य तत्र स्थानसाम्यस्य आश्रयणं यदि कुर्मः, यतः ओ इत्यस्य कण्ठोष्ठम् इति वर्तते, एवं खलु, कण्ठधर्मम् आदाय वयम् अकारं स्वीकुर्मः वा, अथवा ओष्ठधर्मम् आदाय केवलम् उकारं स्वीकुर्मः वा। यतः ओकारे तु धर्मद्वयमपि वर्तते, कण्ठोष्ठत्वेन। कथयति अन्यतरस्थानसाम्याश्रयणे अवर्णादिषु, नाम अ इ उ ऋ लु एते ये सन्ति तेषु यस्य कस्यचित् अनियमेन, नाम यः कोऽपि तर्हि तस्य स्थाने आगच्छेत्, पर्यायेण वा आगच्छेत्, नाम ओकारस्य स्थाने अकारो वा आगच्छेत्, उकारो वा आगच्छेत्। यथा ओकारे अकारस्य यदुच्चारणस्थानं तदुच्चारणस्थानमपि वर्तते ओकारस्य, उकारस्य यदुच्चारणस्थानं वर्तते तदपि उच्चारणस्थानं वर्तते उकारस्य, क्षन्तव्यः ओकारस्य। तर्हि कथयति अनियमेन, नाम केन तत्र आगन्तव्यम् इति अनियमः स्यात्, पर्यायेण वा, नाम कदाचित् एकदा अकारः तस्य स्थाने भवेत् ह्रस्वत्वेन, एकदा उकारः स्यात्। तथा चेत् प्रद्यो इत्यस्य ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः यदि विधेयः, तर्हि ओकारस्य अकारे सति प्रद्य इति अपि रूपं स्यात्, ज्ञानवत् रूपाणि अपि स्युः, कदाचित् उकारः अपि स्यात्, प्रद्यु मधुशब्दवत् रूपाणि अपि स्युः। परन्तु तथा न, अत्र कश्चन विशेषः नियमः स्पष्टतार्थं वक्तव्य एव। अतः तदेव कथयन्नस्ति पर्यायेण वा प्राप्तौ इदम् आरभ्यते, नाम इदं वचनं तत्र आरभ्यते। वचनं वर्तते सूत्रं, सूत्रत्वेन अग्रे पठ्यते। इदञ्च वचनम् अथवा इदं सूत्रम् अस्माभिः अत्र सूक्ष्मतया भवति ज्ञातव्यम्। समीचीनं, यतोहि एतस्य अग्रे शास्त्रे तत्र अन्यत्रापि महती आवश्यकता अस्माभिः तत्र अनुभविष्यते। सूत्रं तत्र वर्तते ए च इघ्रस्वादेशे इति। तत्र एचः इति एकं पदं भवति, प्रथमं यत् पदं भवति, प्रथमं पदम् इदम् एच शब्दस्य षष्ठ्यन्तं पदं भवति, नाम षष्ठी विभक्तिः अत्र अन्ते वर्तते। द्वितीयं पदं भवति इक्, इदं पदं प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति इक्। ह्रस्वादेशे इति च तृतीयं पदं भवति, सप्तम्यन्तं पदं भवति, सप्तमीविभक्तेः एकवचनान्तम् इदं पदं भवति। आहत्य त्रीणि पदानि अत्र वर्तन्ते। समीचीनं। ह्रस्वश्चैषः आदेशश्च ह्रस्वादेशः इत्येवं कर्मधारयः अत्र आश्रयणीयः। अस्तु, व्याख्याता किं कथयन्नस्ति पश्यामः। कथयति आदिश्यते इति आदेशः कर्मणि घञ्, यः आदिश्यते सः आदेशः भवति आङ् उपसर्गपूर्वकात् दिश इति धातोः घञ् प्रत्यये कृते लघुपदगुणे च कृते सति आदेश इति शब्दः सिद्धः भवति। एवं खलु। कथयति अग्रे तस्य ह्रस्वपदेन सह कर्मधारयः इति। आदेश इत्यस्य ह्रस्वपदेन सह कर्मधारयो भवति। ह्रस्वश्चैषः आदेशश्च। कथयति विशेष्यस्य आर्षः पूर्वनिपातः। तर्हि प्रकृते व्याख्यातुः एतेन वचनेन ज्ञायते ह्रस्वशब्दः प्रकृते विशेष्यभूतः वर्तते, आदेशशब्दः प्रकृते विशेषणभूतः वर्तते इति व्याख्यातुः अभिमतम्।
तर्हि ह्रस्वशब्दः यदि सत्यं ह्रस्वशब्दः विशेष्यशब्दः आदेशशब्दश्च विशेषणशब्दः इत्येवं यदि तर्हि आदेशशब्दस्य पूर्वनिपातः स्यात्। सम्यगेव उच्यमानं वर्तते। आदेशशब्दः यदि विशेषणत्वेन अत्र स्वीकृतः तर्हि तस्य पूर्वनिपातः स्यात्। पूर्वनिपाते सति आदेशह्रस्वः इति वक्तव्यम्। एच इगादेशह्रस्वे इति सूत्रं वक्तव्यं, परन्तु तथा न उक्तम्। एच इघ्रस्वादेशे इत्युक्तम्। तर्हि वस्तुतः विशेषणस्य पूर्वनिपातः भवति। विशेषणं विशेष्येण बहुलम् इति सूत्रमपि तत्र अस्माभिः अग्रे पठिष्यते। एवं किल, विशेषणस्य पूर्वनिपातः भवति, तथापि प्रकृते विशेषणस्य पूर्वनिपातः न, विशेष्यस्य ह्रस्व इत्यस्य एव पूर्वनिपातः दृश्यते। तत्र आर्षत्वात् तस्य विशेष्यस्य अस्माभिः पूर्वनिपातः वक्तव्यः इति कश्चन विशेषः। समीचीनं। ततः अग्रे कथयति, आदेश इति निर्धारणसप्तमी। नाम तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यस्य नायं विषयः। एषा निर्धारणसप्तमी वर्तते। तत् सूत्रार्थं यदा वयं ज्ञास्यामः तदा इतोपि स्पष्टता भविष्यति। सौत्रम् एकवचनं, नाम अत्र एकवचनं यद् वर्तते तत् सौत्रं भवति। सौत्रत्वात् तत्र एकवचनस्य अस्माभिः सङ्गतिः द्रष्टव्या। नाम एचः इक्, नाम एचस्तु बहवः सन्ति। एच् एचौ एचः एवं खलु। इक् ह्रस्वादेशे, अतः इक् इति एकवचनं यद् वर्तते तस्य सौत्रत्वात् साधुत्वमत्र मन्तव्यम्। अथवा इक् प्रत्याहारे ये वर्णाः सन्ति तेषां वर्णानां क्रमशः एज्भिः सह अन्वयः अथवा सम्बन्धः अत्र स्थापनीयः। सम्यक्। तदाह, नाम तदिदं सर्वं मनसि कृत्य ततः अग्रे सूत्रार्थं कथयति। किमाह आदिश्यमानेषु इत्यादिना इति। मूले सूत्रार्थं पश्यामः। आदिश्यमानेषु ह्रस्वेषु एचः इगेव स्यात्। एतद् सारल्यदृष्ट्या एवमपि वक्तुं शक्यते। एचः स्थाने आदिश्यमानाः सन्ति ये ह्रस्वादेशाः ते इग् वर्णाः एव स्युः, नाम इग् एव स्यात् इति। एवं खलु। तर्हि किं? तर्हि तदेव, नाम अकारस्य निवृत्तिः भवति। इक एव गृह्यते तत्र। अ उ इति मेलनेन ओ इति जातः, तर्हि अकारः निवृत्तः, उकारः एव तस्य स्थाने ह्रस्वादेशत्वेन भविष्यति। एवमेव ए इत्यस्य स्थाने अथवा ए इत्यस्य निर्माणम् अ इ इति आभ्यां जातं, तथापि तत्र अकारः निवृत्तः भविष्यति, इकारः एव गृहीतो भविष्यति। अकारः कथं कथं प्राप्नुवन्नस्ति इति अस्माभिः पूर्वपक्षे दृष्टं। यतः अकारः अपि ह्रस्वः वर्तते, अकारस्य यदुच्चारणस्थानं तदपि ओकारे अस्ति अथवा तत्र एकारे अपि अस्ति। अतः अन्यतरत्वेन तस्य प्राप्तिः अत्र जायमाना आसीत्। सा प्राप्तिः अत्र प्रतिषिद्धा। अपि च ओकारः चेत् उकारस्य एव ह्रस्वत्वेन विधानं भवति। एकारः चेत् इकारस्य एव तत्र ह्रस्वत्वेन विधानं भवति, एकारस्य स्थाने अथवा ओकारस्य स्थाने उकारस्य इति वा। समीचीनम्। अस्मिन् विषये व्याख्याता अपि अग्रे कथयिष्यति। ततः पूर्वं किञ्चित् टेक्स्चुवल् क्रिटिसिसम् अर्थात् पाठसमालोचनं कुर्वन् अस्ति ग्रन्थकारः, व्याख्याता। कथयति, मध्ये
मध्ये मध्ये इत्यपपाठः तद्योगे षष्ठ्याः एव औचित्यात्। नाम यदि भवतां पुरतः एतादृशः पाठः कौमुद्याम् एचिघ्रस्वादेशे इत्यस्य सूत्रस्य अर्थस्य दृश्यमानः वर्तते तर्हि तत्र सः पाठः एवं स्यात्। कथम्? आदिश्यमानेषु ह्रस्वेषु मध्ये एचः इगेव स्यात् इत्यपि कौमुदीग्रन्थेषु पाठः दृश्यते। परन्तु सः पाठः न युज्यते, सः अपपाठः। कथं तत्र वक्तव्यम्? आदिश्यमानेषु ह्रस्वेषु अथवा ह्रस्वानां मध्ये इत्येव वा तत्र वक्तव्यम्। तर्हि आदिश्यमानेषु इत्यपि न भविष्यति। आदिश्यमानानां ह्रस्वानां मध्ये एचः इयेव स्यात्। अथवा एचः स्थाने आदिश्यमानाः सन्ति ये ह्रस्वाः तेषां मध्ये एचः इयेव स्यात्। परन्तु सौभाग्यवशात् अस्माकं पुरतः तादृशः पाठः नास्ति। यदि भवतां पुस्तके तादृशः पाठः भवति तदा तत्र अवगच्छन्तु दोषः वर्तते। सः पाठः न भवति, सः अपपाठः। कथञ्चित् कस्यचित् प्रमादवशात् सः अपपाठः प्रवृष्टः। कुतः? तद्योगे षष्ठ्या एव औचित्यात्। नाम मध्यशब्दः यदि पठितः तर्हि मध्यशब्दयोगे तत्र षष्ठीविभक्तिः एव वक्तुं तत्र उचिता भवति। षष्ठीविभक्तेः एव तत्र औचित्यं वर्तते इति भावः। एवं खलु? ततः कथयति इगेवेति। मूले उक्तं खलु सूत्रार्थकथनसमये इगेवेति। आम्, परन्तु अत्र किञ्चित् कथयितुम् इच्छामि। मध्ये इत्यपपाठः तद्योगे षष्ठ्या एव औचित्यात्। एषा पङ्क्तिः शेखरस्य वर्तते, शेखरात् स्वीकृता वर्तते। नाम शब्देन्दु शेखरे नागेशः एवं रीत्या कथयति, नागेशः इत्थं प्रतिपादयति। समीचीनम्। ततः अग्रे किमस्ति इति पश्यामः। अस्तु, इगेवेति इत्युच्यते। कथयति? तेन अकारव्यावृत्तिः फलं नैव फलमिति न, तेन अकारव्यावृत्तिः फलतीति भावः। नाम अकारः यः वर्तते तस्य निवृत्तिः भवति। यतः एकारो वा भवतु ओकारो वा भवतु, समीचीनं, तस्य तत्र विद्यमानः यः ओ वर्तते अथवा ए वर्तते तस्य स्थाने अकारः भवितुं नार्हति, अपि तु ओकारः एव भवति इति विशेषः। समीचीनम्। अग्रे कथयति, यद्यपि इकश्चत्वारः एचोप्येवं नाम इक् प्रत्याहाराः, इक् प्रत्याहारे वर्तन्ते ये वर्णाः ते चत्वारः एव। इ उ ऋ लु। अग्रे कथयति एचोप्येवं नाम एचः ये वर्तन्ते तेपि एवम् अर्थात् तेपि चत्वारः एव वर्तन्ते। तथापि स्थान्यादेशानां यथासङ्ख्यं न भवति इति। नाम प्रकृते आदेशाः सन्ति ये चत्वारः, इकः, स्थानिनश्च ये सन्ति चत्वारः, एचः, एते समानसङ्ख्याकाः वर्तन्ते। तथापि यथासङ्ख्यमनुदेशः समानाम् इति न प्रवर्तते। कुतः? व्याख्यानात्। एवं खलु? कथयति न ह्ययम् अपूर्वविधिः। नाम एषः कश्चन अपूर्वविधिः नास्ति, किन्तु नियमविधिः। किन्तु एषः नियमविधिरेव वर्तते इति भावः। नाम पूर्वं कस्यचित् विधेः करणम् इदं, नाम पूर्वं कश्चन विधिः कृतः, तस्य अपवादत्वेन पुनः एषः विधिः उपस्थाप्यमानः वर्तते।
इत्यादिकं किमपि नास्ति। अयं तु नियमविधिरेव वर्तते। कथयति यथा प्राप्तमेव नियम्यते इति। नाम यथा यस्य स्थाने यः वर्णः प्राप्तः वर्तते तद्वदेव नियम्यते। नाम ओ इति वर्तते, तर्हि ओ इत्यस्य स्थाने तत्र अकारस्य उकारस्य च मध्ये उकारस्य एव प्राप्तिः भवति। एवं खलु? एवमेव एकारः इत्यत्र अकारः इकारः च यः वर्तते, एतद् वर्णद्वयं वर्तते, अनयोः द्वयोः वर्णयोः तत्र इकारस्य एव तत्र प्रवृत्तिः भवति इति भावः। एवं खलु? एवं क्वचित् कुतः इदमुच्यते, यतोहि ऐकारस्य स्थाने अपि अयम् इकारः भवति, औकारस्य स्थाने अपि अयम् उकारः एव भवति। यदि यथासङ्ख्यं स्यात् तर्हि ऐ ए ओ ऐ तृतीयस्थाने वर्तते ऐ, तस्य तृतीयस्थाने विद्यमानस्य ऐकारस्य स्थाने ह्रस्वः इकारः यः इक् प्रत्याहारे द्वितीयस्थाने वर्तते तस्य प्रवृत्तिः न स्यात् खलु? एवमेव औकारः ए ओ ऐ औ चतुर्थे स्थाने वर्तते, तस्य स्थाने अ इ उ तृतीयस्थाने इक् प्रत्याहारे यः वर्तते तस्य सः आदेशत्वेन तत्र न तिष्ठेत खलु, वा न वा? अतः यथासङ्ख्यत्वम् अत्र नास्ति। अत्र तदेव प्रकृते यथा प्राप्तमेव नियम्यते। नाम यथा प्राप्तं, यत्र यस्य यथा स्थानादिसाम्यं वर्तते तद्वद् सः तत्र प्रवृत्तः भविष्यति इति भावः। एवं खलु? ऐकारस्य इकारादेशः इत्यादिकं तु अस्माभिः तत्र किं तद् उदाहरणम् अतिरिकुलम् अतिरिकुलम् इत्यादिषु पठिष्यते। सम्यक् प्रकृते अपि प्रकृतप्रकरणे अपि अग्रे प्ररीणी तत्र प्ररि इति यः शब्दः साधितः तत्र प्ररै इति भवति। रै इत्यत्र यः ऐकारः तस्य ऐकारस्य इत्वविधानत्वेन अस्माभिः अत्रापि ऐकारस्यापि अवलोकयिष्यते, औकारस्यापि अवलोकयिष्यते। सुनौ इति औकारान्तः शब्दः, तस्यापि ह्रस्वत्वेन उकारः भविष्यति। अतः तदिदं सर्वमपि यदा यथासङ्ख्यत्वम् अत्र न परिगण्यते तदा एव सम्भवति। अन्यथा अपेक्षितस्य स्थाने अनपेक्षिते आदेशे सति अनिष्टरूपप्रवृत्तिः भवेत्। समीचीनम्। अग्रे कथयति एचां हि पूर्वभागः अवर्णसदृशः, नाम तत्रैव प्रतिपादयन्नस्ति। एचां हि पूर्वभागः अवर्णसदृशः, एवम् अय्यौ च त्रयाणामपि। उत्तरभागस्तु इवर्णोवर्णसदृशः। उत्तरभागः यः वर्तते तत्र क्वचित् इकारः वर्तते, क्वचित् उकारः वर्तते, नाम तत्सदृशः, तत्तुल्यः, समानः। कथयति तत्र पूर्वभागसादृश्यम् अवर्णस्य अस्ति। नाम पूर्वभागसादृश्यं तु अवर्णस्य अस्ति, तस्य कथयति अवर्णस्य अस्ति, कथयति तस्य च इग्रहणेन निवृत्तौ। नाम सूत्रे एच इघ्रस्वादेशे इत्यत्र इग्रहणं कृतमिति कृत्वा इग्रहणेन एव तस्य निवृत्तिः भवति। कथयति इवर्णसादृश्यमात्रमादाय एकारस्य ऐकारस्य च इवर्णः, नाम एकारस्य ऐकारस्य च स्थाने इवर्णः भवति। इवर्णसादृश्यं पुरस्कृत्य कथयति उवर्णसादृश्यात् ओकारस्य औकारस्य च उवर्णः, ओकारस्य औकारस्य च स्थाने सादृश्यं पुरस्कृत्य उवर्णः एव भवति इति व्यवस्था न्यायप्राप्ता। नाम एषा व्यवस्था अत्र न्यायेन लभ्यते। नाम एचिघ्रस्वादेशे इति यः अयं विषयः अस्माभिः आरब्धः वर्तते। समीचीनं। नाम न्यायः तत्र कः? तदेव साम्य अथवा सादृश्यं विलोक्य एव तत्र
अस्माभिः निर्णयः स्वीकर्तव्यः, न तु यथासङ्ख्यमनुदेशसमानाम् इत्यस्य प्रवृत्तिः अत्र कारणीया इति भावः। कथयति यथा प्राप्तामेव अत्र तत्र यथा प्राप्ताम् इति नास्ति, यथा प्राप्तानाम् इति वक्तव्यं। यथा प्राप्तानामेव च नियम्यते इति न यथासङ्ख्यम् इति। नाम यथा यः सादृश्यं पुरस्कृत्य यः इक्वर्णः यस्य एचः स्थाने प्राप्यमाणः वर्तते इत्येवं रीत्या एव अत्र नियमः क्रियते। यथासङ्ख्यत्वं तु अत्र नास्ति। यथासङ्ख्यमनुदेशसमानाम् इत्यस्य तु प्रवृत्तिः अत्र नास्ति। समीचीनम् इति एतावता स्पष्टतायै प्रतिपत्यै व्याख्यात्रा अस्माकं कृते बोधितं कस्य स्थाने कस्य प्रवृत्तिरिति। एवं किल। अग्रे कथयति ततश्च प्रद्योशब्दे ओकारस्य उकारः ह्रस्वः। प्रद्योशब्दः यः अस्माभिः आरब्धः एव वर्तते ओकारान्तेषु प्रकृष्टाद्यौः यस्य इत्येवं रीत्या यस्य विग्रहः अस्माभिः कृतः वर्तते। कथयति प्रद्योशब्दे ओकारस्य उकारः ह्रस्वः, नाम उकारः ह्रस्वः तत्र भवति इति अभिप्रेत्य उदाहरति। प्रद्यु इत्यादि मूले पश्यन्तु, प्रद्यु प्रद्युनि प्रद्यूनि प्रद्युना इत्यादि, नाम प्रथमाविभक्तौ रूपाणि भवन्ति, दत्तानि एव सन्ति मूले। प्रद्यु प्रद्युनि प्रद्यूनि एवं सम्बोधने हे नाम तदेव नलुमताङ्गस्य इत्यस्य अनित्यत्वात् परतः नाम प्रत्ययलक्षणत्वे सति ह्रस्वस्य गुणः इत्यनेन गुणे सति गुणस्य पक्षे हे प्रद्यो इति रूपम्, अन्यथा हे प्रद्यु इति रूपं भवति। समीचीनम्। ततश्च द्विवचने हे प्रद्युनि इति रूपं, बहुवचने हे प्रद्यूनि इति च रूपं तत्र अस्माभिः बोध्यम्। समीचीनम्। द्वितीयायां प्रद्यु प्रद्युनि प्रद्यूनि एवं रीत्या। प्रद्युनेत्यादि इति व्याख्याता अपि किं कथयन्नस्ति पश्यामः। प्रद्युनेत्यादि को अर्थः नाम प्रद्युना इत्यादीनि अपि रूपाणि भवन्ति, परन्तु व्याख्याता तु भिन्नरीत्या इङ्गितं कुर्वन्नस्ति। किं कथयति प्रद्यु इत्यादीनि इत्यादि, कदाचित् प्रद्युना इत्यादि इत्यपि स्यात्। अस्तु पश्यामः किं कथयितुम् इच्छति। कथयति ननु पुन्नपुंसकयोः प्रकृष्टस्वर्गवत्वम् एकमेव प्रवृत्तिनिमित्तं भवति इति योजयन्तु अवगमनाय। प्रवृत्तिनिमित्तं भवति इति टादौ पुंवत्वविकल्पः कुतः न इत्यतः, नाम टादौ परतः पुंवत्वस्य विकल्पः कुतो न सम्भवति इत्यतः इह न पुंवत्। कथयति अत्र पुंवत् भावः न भवति, मूले उक्तं खलु इह न पुंवत् इति। कुतित्यतः यदिङन्तम् इति। कथयति यदिङन्तं प्रद्यु इति तस्य भाषितपुंस्कत्वाभावात्। कथयति प्रद्योशब्दः ओदन्तः पुंसि, एवं खलु। प्रद्युशब्दस्तु उदन्तः नपुंसके एव भवति खलु। प्रद्युशब्दः यः ह्रस्वविधानानन्तरम् अस्माकं सविधे लब्धः वर्तते उकारान्तः, सः उकारान्तः शब्दः तु भाषितपुंस्कः न भवति खलु। यः भाषितपुंस्कः भवति सः ओकारान्तः वर्तते, एवं खलु। एवं खलु। कथयति उदन्तः नपुंसके नैव किम् उक्तवान्। प्रद्योशब्दः ओदन्तः पुंसि, प्रद्युशब्दस्तु उदन्तः नपुंसके। तथा च पुंसि प्रद्योशब्दस्य भाषितपुंसकत्वेपि नपुंसके प्रद्युशब्दस्य तदपेक्षया भिन्नत्वेन भाषितपुंसकत्वाभावान्न पुंवत्वम् इत्यर्थः।
अतः भाषितपुंसकत्वम् अत्र न भवति, तदभावात् अत्र पुंवत्वमपि न भवति इति अर्थः अत्र अवगन्तव्यः इति कथयति। एवं खलु। अत्र मतभेदः वर्तते, अतः येषां मतभेदः वर्तते तत्तु अग्रे द्रक्ष्यामः। अन्यानि रूपाणि अत्र द्रक्ष्यामः। आदौ मूले उक्तं खलु, यदिगन्तं प्रद्यु इति तस्य भाषितपुंसकत्वा तस्य भाषे नाम किमुक्तम्, इह न पुंवत्। मूले आदौ उक्तम् इह न पुंवत्। कुतः? यदिगन्तं प्रद्यु इति तस्य भाषितपुंसकत्वाभावात्। एवम् अग्रेपि नाम अन्यानि अपि रूपाणि अत्र सर्वाणि प्रद्युना इत्यादीनि अवगन्तव्यानि। तर्हि कथं रूपाणि? प्रद्युना प्रद्युभ्यां प्रद्युभिः इति तृतीया, चतुर्थी प्रद्युने प्रद्युभ्यां प्रद्युभ्यः, पञ्चमी प्रद्युनः प्रद्युभ्यां प्रद्युभ्यः, षष्ठी प्रद्युनः प्रद्युनोः प्रद्यूनां, सप्तमी प्रद्युनि प्रद्युनोः प्रद्युषु। इत्येवं रीत्या अन्यानि अपि रूपाणि अत्र अवगन्तव्यानि। सम्यक्। आम्, केचित्तु नाम अत्र केचन किञ्चित् अन्यविधरीत्या प्रतिपादयन्ति, तेषां मते कथयन् अस्ति। केचित्तु पुंसि यः प्रद्यौशब्दः ओदन्तः, नाम प्रद्यौशब्दः यः पुंलिङ्गे अपि भवति ओकारान्तः, स एव इदानीं नपुंसकः। नाम प्रद्यौशब्दः यः आसीत् तस्यैव ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वत्वेन विधानं कृतं। कथयति, तस्य ह्रस्वान्तत्वे अपि, ह्रस्वान्तत्वमस्ति चेदपि एकदेशविकृतस्य अनन्यत्वात्। एवं किल, नाम एकदेशविकृतम् अनन्यवत्, एकदेशविकृतम् अन्यवत् न भवति। एवं खलु। कथयति, अतः पुंवत्वविकल्पः अस्त्येवेत्याहुः। अतः कृत्वा पुंवत्वस्य विकल्पः अत्र भवत्येव इति आहुः इति केचन कथयन्ति इति भावः। तेन किं? तेन विकल्पेन रूपाणि भविष्यन्ति तेषां मते। चतुर्थ्यां प्रद्युने इति यत्र वर्तते तत्रैव पुंवदुभावपक्षे प्रद्यवे, पञ्चम्यां प्रद्योः, षष्ठ्यां प्रद्योः, सप्तम्यां प्रद्यौ इति इमानि रूपाणि तत्र षष्ठी द्विवचने, बहुवचने, सप्तमी द्विवचने चापि विभिन्नानि रूपाणि तत्र अवलोकितानि भविष्यन्त्येव किल। वा न वा? अग्रे कथयति, एवमग्रेऽपि इति। एवम् अग्रेऽपि ज्ञेयम्। नाम अन्यानि रूपाणि अत्र बोध्यानि, तानि च अस्माभिः उक्तान्येव। नैव, एवमग्रेऽपि इत्यस्य अर्थः कः अस्ति तद् व्याख्यातः कथयन् अस्ति। नाम प्ररिसूनु इत्यादावपि इत्यर्थः। नाम तेषाम् इदं मतम् अग्रेऽपि अस्ति। केचन इत्थं प्रतिपादयन्ति, तं विषयं भवन्तः अग्रेऽपि अवगच्छन्तु। प्ररिसूनु इत्यादावपि इत्यर्थः इति अभिप्रायः वर्तते मूले ग्रन्थकारस्य इति व्याख्यातः कथयति। यद्यपि प्ररि इत्यत्र भिन्नः शब्दः, सुनु इत्यत्रापि भिन्नः शब्दः, तद्विषये वयम् अचिरेण अग्रे पठिष्यामः। एवं किल। इत्येवं रीत्या अत्र इमानि रूपाणि सिद्धानि भवन्ति। व्याख्यातः कथयति, इत्योदन्ताः, नाम एवं प्रकारेण ओकारान्ताः एते शब्दाः अत्र निष्पन्नाः भवन्ति। मूले अपि च उक्तम्, इत्योदन्ताः। इदानीम् अग्रे कथयति व्याख्यातः, अथ ऐदन्ताः निरूप्यन्ते इति। ऐकारान्ताः सन्ति ये शब्दाः, तेषां निरूपणम् अधुना वयं कुर्मः इति भावः।
सम्यक् कथयति। वस्तुतः ऐकारान्तानामेव चर्चा भविष्यति, परन्तु ततः पूर्वम् एकारान्तस्य विषयेपि किञ्चित् चर्चां कुर्वन् अस्ति। कथयति एकारान्तस्य उदाहरणं तु, नाम मूले एकारान्तस्य उदाहरणं न दत्तम् अविशेषात्। कथयति एकारान्तस्य उदाहरणं तु स्मृतः इह येन सः स्मृतेः इति। येन इह स्मृतः, एवं खलु। स्मृते इति उदाहरणं भवति, स्मृतेः इति वयं साधितवन्तः। कथयति सुशोभनः स्मृतेः यस्य, आदौ स्मृतेः इति साध्यते अत्र, एवं खलु। स्मृतः इह येन सः स्मृतः इति तु पुल्लिङ्गे अस्माभिः एकारान्तपुल्लिङ्गनिरूपणावसरे एषः शब्दः साधितः, निर्मितः, व्युत्पादितः। सुशोभनः स्मृतेः यस्य, अत्र कुलस्य इति अध्याहार्यं, नपुंसकलिङ्गे विद्यमानस्य कुलस्य इति पदमत्र अध्याहृत्य योजनीयं। यस्य कुलस्य तत् सुस्मृति, नाम तत्कुलं सुस्मृतिकुलम् इति बोध्यम् इत्यादि बोध्यं, नाम सुस्मृति इति रूपं तत्र भवति इति भावः। समीचीनं। तर्हि प्रकृते नाम एकारान्तशब्दस्य अस्य अपि रूपाणि वारिशब्दवत् ज्ञेयानि। तुल्यप्रवृत्तिनिमित्तकत्वम् अस्य शब्दस्य पश्यामः तर्हि विकल्पेन पक्षे अपि रूपाणि अत्र भविष्यन्त्येव, एवं खलु। अतः तद् सुस्मृति, सुस्मृतिनी, सुस्मृतीनि, हे सुस्मृते, हे सुस्मृति, हे सुस्मृतिनी, हे सुस्मृतीनि द्वितीया। सुस्मृति, सुस्मृतिनी, सुस्मृतीनि तृतीया। सुस्मृतिना, सुस्मृतिभ्यां, सुस्मृताभिः चतुर्थी। सुस्मृते पुंवद्भावविकल्पश्चेत् सुस्मृतये, सुस्मृतिभ्यां, सुस्मृतिभ्यः तृतीया बहुवचने सुस्मृतिभिः इत्येव। अस्तु, पञ्चमी सुस्मृतिनः पक्षे सुस्मृतेः यदि पुंवद्भावविकल्पः, सुस्मृतिभ्यां द्विवचने, सुस्मृतिभ्यः बहुवचने। षष्ठी सुस्मृतिनः सुस्मृतेः, सुस्मृतिनोः पक्षे सुस्मृत्योः, सुस्मृतीनां। सप्तम्यां सुस्मृतिनि, पुंवद्भावपक्षे सुस्मृतौ द्विवचने, सुस्मृतिनोः, सुस्मृतिषु इत्येवं रीत्या अस्य अन्यानि रूपाणि अपि अत्र अस्माभिः बोध्यानि। समीचीनम्। इति नाम एकारान्तः शब्दः मूलेन दत्तः, व्याख्यातारः क्षन्तव्यः अध्येतारः स्वयमेव अत्र अवगत्य रूपं ज्ञात्वा साधयिष्यन्ति इति कृत्वा। समीचीनं। ततः ऐकारान्तशब्दविषये तु मूले उक्तं वर्तते। ऐकारान्तस्य शब्दस्य विषये यानि रूपाणि प्रदत्तानि वर्तन्ते तानि रूपाणि कथं सिद्ध्यन्ति, कानि च तानि वर्तन्ते इति एतस्मिन् विषये वयं तत्र अग्रिमे पाठे द्रक्ष्यामः। इतः परं परिमितः एव भागः, नाम न्यून एव भागः अस्य प्रकरणस्य अवशिष्टः भवति। मन्ये अग्रिमः पाठः अस्माकं क्रमे अन्तिमः पाठः अजन्तनपुंसकलिङ्गप्रकरणस्य स्यात्। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च प्रकृते
अजन्तनपुंसकलिङ्गप्रकरणस्यास्य 12 पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।